एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यः स्वयं कृत्तिवासाः कान्ता सम्मिश्रदेहोऽप्यभिषयमनसां यः परस्ताद्यतीनाम् अष्टाभिर्यस्य कृत्स्नं जगदपितनुर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु सवस्तामसु वृत्तिमीशः। परम सम्माननीयाः अस्य कार्यक्रमस्य समर्चनीय पुरुषाः माधव देशपांडे महोदयाः अस्माकं समेषाम् अभिनन्दनीयाः यशस्विनः कुलपतिवराः प्रोफेसर पाठक महोदयाः अस्माकं विशेषतः श्रद्धेयाः अन्ये भवन्तः देशात् विदेशेभ्यश्च समागताः महनीयाः विद्वांसः विदुष्यश्च अहं सर्वासां वा नामग्रहम् इदानीं कर्तुं न शक्नोमि। अस्माकं मित्रमणिः ऋषिराज पाठक महोदयः अपि सर्वैः अपि इदानीम् अयं कार्यक्रमः महता उल्लासेन उत्साहेन क्रियमाणः वर्तते। अवश्यमेव कथं न अस्माकं शास्त्रीया इयं परम्परा माधवः अर्चनीयः। अस्माभिः बहु पूर्वमेतत् सर्वमपि गुरुवर्याणां मुखारविन्दादपि श्रुतमासीत्। तेषां या पत्रिका अर्वाचीन संस्कृतं नाम्ना इदानीं प्रकाश्यते तत्रापि भवतां काव्यं मन्ये अस्माकं साहित्य अकादमी द्वारा प्रकाशिता या पत्रिका संस्कृत प्रतिभा तत्रापि भवदीया कविता अनेकधा पठिता परिशीलिता च। अवश्यमेव भवन्तः अभिनन्दनार्हाः सन्ति। इदानीं गतदिवसे एव अयं महान् पर्वताकारः भारः मयि विन्यस्तः अस्माकं वाक्पटुना मित्रमणिना श्रीमता ऋषिराज पाठकेन। अहम् अद्य दर्शं विस्मितः सञ्जातः यत् अस्माकं गुरुवर्याणां यः उपदेशः आसीत् यत् नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी सदने सदने जन जन वदने जयतु चिरं कल्याणी सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा छल छल कल कल प्रवहतु दिशि दिशि छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा इदम एव कार्यं भवन्तः आचार्याः माधव देशपांडे महोदयाः अस्माकं भारत देशे लब्धजन्मानः पुणे स्थलात् संस्कृतं सर्वमपि समधीत्य देशान्तरं गताः दिशि दिशि संस्कृतं प्रचारयितुं भवन्तः इदानीम् अमेरिका देशे संस्थिताः सन्ति। अवश्यमेव अयम् उपक्रमः अस्माकं यशस्शेषाणाम् आचार्य वासुदेव द्विवेदी महोदयानां किञ्च तेषां यशस्विनां यशस्कायानां महापुरुषाणाम् अस्ति। यतो हि महाजनो येन गतः सपन्था अस्ति नाधिकः अवसरः वक्तव्यस्य प्रस्तुतमेव आचरामः। यतो हि वाचस्पति मिश्रेण सांख्यकारिकायाः यत्र या टीका कृता वर्तते तत्र तेन एकं बहु सुन्दरं कथ्यम् उपस्थापितं। सांख्यतत्त्वकौमुद्याम् आदौ एव प्रथमा कारिका व्याख्याता ततः प्राक् प्ररोचना या रचिता तैः तस्यां ते वदन्ति यद् वक्ता कीदृशः स्यात् इह प्रतिपित्सितम् अर्थं प्रतिपादयन् प्रतिपादयिता भवति अवधेय वचनः अप्रतिपित्सितम् अर्थं तु प्रतिपादयन् नायं लौकिकः नापि परीक्षकः इति प्रेक्षावद्भिः उन्मत्तवद् उपेक्ष्येत। इमामेव रीतिम् अनुसृत्य अहं सांख्यस्य विद्यार्थी इदानीं साक्षात् विषयमेव उपकल्पयामि उपस्थापयामि। मान्याः अत्यन्तमेव सुन्दरः अयं ग्रन्थः अभिनन्दन ग्रन्थः यस्य अद्य लोकार्पणम् अन्तर्जालद्वारा क्रियते। अहं तु अद्य ऋषिराज मित्रमणिं भवेमि कथम् अंतर्जाल आभासिक पटल द्वारा एतत् क्रियते कथं न गुरुवर्याणां देववाणी परिषदा
भौतिक रूपेण अयं कार्यक्रमः समनुष्ठितः गुरुवर्याः गताः किं तत् स्थलं तेषां सर्वमपि वैभवम् वयमपि शिष्याः तेषां तर्हि कथं न तत्र प्रतिवर्षं विशेषरूपेण यद्यपि बहवः कार्यक्रमाः भवन्ति अयमपि कार्यक्रमः यद्यपि अद्य अन्तर्जालद्वारा समनुष्ठितः किन्तु भौतिकरूपेणापि तस्मिन् तीर्थे करणीयः एव भाविकाले अस्माभिरिति अस्माकं कश्चन विशेषानुरोधः वर्तते। आदौ मित्रमणिना ऋषिराज पाठकेन बहु सुन्दरम् उपस्थापितं तदनन्तरं प्रियवरेण अनुष्कल्पेन वत्सदेशराजेन सम्पादकीयं तदंशं च सः मित्रमणिः उपस्थापितवान् तेन सम्पादकीयांशः उपकल्पितः तत्रापि बहु सुन्दरः भावः यतोहि एकः एतादृशः युवा इदानीम् अपेक्षितः वर्तते यः कार्याणि कुर्यात् भवन्ति विज्ञाः लब्ध्वा पदं तत्रैव किं फेविकोलवत् भवन्ति सिद्धाः न इदानीं किमपि करणीयम् इति सिद्धम् आत्मानं ते धन्यं तत्र आत्मानं धन्यं मन्यमानाः तत्रैव जीवनं यापयन्ति किन्तु इदानीं ये सन्ति मादृशाः अवादृशाः युवानः सन्ति प्रेरकाः सन्ति कार्यकर्तारः सन्ति तेषामेव योगबलेन इदानीं संस्कृतं जीवति प्रसरति दिशि दिशि उपसर्पति इति वयं मन्यामहे तदर्थं सम्पादकवर्याय अस्मै बन्धवे हार्दिकं धन्यवादं समर्पयामि। अहं पठितवान् अद्य आद्योपान्तं तत्र सिंहावलोकनन्यायेन सर्वं ग्रन्थं विलोकितवान् तत्र एकं पद्यं मया प्राप्तं धर्मदत्त चतुर्वेदी गुरुवर्याणां तस्मिन् पद्ये वत्सदेशराजस्य कृते किमपि काचित् भावना किमपि भावनम् उपकल्पितम् अस्ति। अयमेव जनः विशेषरूपेण अस्य उपकल्पस्य कृते धन्यवादार्हः अभिनन्दनीयाः पाण्डे महोदयः सन्ति। यथा वा मार्च मासस्य 14 दिनाङ्के 2023 इस्वीवर्षे अन्तर्जालद्वारा अयं सङ्कल्पः कृतः इयं सङ्कल्पना गुरुभिः कृता गुरवः तादृशः एव आसन् वार्धक्ये अस्माकं मन्ये विशेषः सङ्गमः जातः अहमपि इदानीं साक्षात् अनुभवामि यत् तेषामेव अन्तेवासी इव सञ्जातोऽस्मि। बहूनि कार्याणि बहवः कार्यक्रमाः अस्माभिः अन्तर्जालद्वारा समनुष्ठिताः तत्र तत्र तेषां सद्य उपस्थितिः भवति कदाचित् वदन्ति स्म अरे तिवारी जी जरा शर्ट तो पहन लेने दीजिए या तो दाढ़ी नहीं बनाई और आप वर्चुअल में बुला दिए एतावान् स्नेहः तेषाम् आसीत् अस्मासु अनेकानि चलचित्राणि यूट्यूबे स्थापितानि सन्ति तेषाम् अस्तु इदानीं तान् यशस्शेषान् अहम् इतः एव प्रणौमि। तर्हि मार्च मासस्य 14 दिनाङ्के 2022 इति वर्षे अयं सङ्कल्पः गृहीतः पुनश्च तेषाम् 11 दिनाङ्के मई मासे सद्यः एव तत्र परलोकगमनम् अभूत्। वयं सहैव उत्कर्ष महोत्सवे उपस्थिताः वार्तालापमपि कृतवन्तः किन्तु दौर्भाग्यम् अस्माकं किमपि सञ्जातं तेषाम् अयं सङ्कल्पः मनसि एव किन्तु तेषां प्रियेण शिष्येण धीमता ऋषिराजपाठकेन अयं देववाणी परिषद द्वारा अयं सङ्कल्पः पूरितः वत्सराज सहयोगं समवाप्य तदर्थम् इदानीं सर्वे जनाः विशेषरूपेण अभिनन्दनीयाः सन्ति। तत्र अहं हिंदी भाषायां लिखितं भावं गुरुवर्याणां पठन् आसम् तत्र बहु किञ्चित् पठितवान् गुरुवर्याः किं किं न लिखितवन्तः ते तु माधव नाम विषये एव बहु किञ्चित् चिन्तितवन्तः यत् अस्माकं गृहे नामानि यानि भवन्ति तानि देवनामानि भवन्ति तत्र नाम स्मरणलाभः अपि भवति किन्तु ते लिखितवन्तः काचित् स्त्री स्वपुत्र्याः नाम श्लेष्मा इति कृतवती ते उक्तवन्तः श्लेष्मा इति कथं ते लिखन्ति यद् इदानीं याः मातरः भवन्ति यदि तासां जी जी यदि तासां यदि वार्ता न मन्यते तर्हि
जल में वास मकर से वैर इति कर्तुं शक्यते, अतः तासां तासां रक्षितं नाम अपि ग्राह्यं भवति। ते उक्तवन्तः टीटु पिण्टु इति नाम अपि क्रियते तन्न साधु। अस्माकम् आचार्याणां नाम माधवः इति प्रभु नाम वर्तते, नाम संकीर्तन लाभः पुण्यमपि प्राप्यते। अनेनैव प्रकारेण तैः स्वकीया भावना प्रकटीकृता वर्तते। अस्य ग्रन्थस्य रूपरेखा विषये यदि वक्तव्यमस्ति तत्र सारल्येन संक्षेपेण अहं स्वकीयान् भावान् प्रकटीकरोमि यत् किञ्चित् संकलितवान् अस्मि। ततः विशेष रूपेण तु एतत् वक्तव्यमस्ति एव यत् अभिनन्दनं कस्य क्रियते, यः किञ्चित् समाजस्य राष्ट्रस्य कृते कार्यं विशिष्टं कृतवान् स्यात्। अयं महानुभावः तु अस्माकं देशं परित्यज्य संस्कृतिं प्रचारयन् वर्तते विदेशे। अस्य वैशिष्ट्यं तु बहु गुणितम् अधिकम् अस्ति। अतः अयं जनः विशेषरूपेण अभिनन्दनार्हः इति अस्माकं मतं, मम पक्षः अस्ति। अस्य ग्रन्थस्य आदौ सम्पादकीयम् अस्ति। तत्र वत्स देशराज शर्मा स्वकीयं भावं लिखितवान् वर्तते। प्रेरणाशीराशिः यशश्शेषः रमाकान्त गुरुवर्याणामेव वर्तते, यस्य अंशः मया उपस्थापितः एव। देववाणी परिषत् पक्षतः ऋषिराज पाठकस्य भावना अपि वर्तते। तदनन्तरम् अयं ग्रन्थः पञ्चाध्यायेषु विभक्तः वर्तते। प्रथमाध्याये माधवमङ्गलम्। अच्छा, अस्य ग्रन्थस्य नाम बहु सुन्दरं रचितमस्ति। येन केनापि अस्य अभिनन्दन ग्रन्थस्य अध्याय नामानि प्रकल्पितानि स जनः मया इदानीं भूयसा प्रणम्य। प्रथमाध्याये शुभाशंसनम् आशीर्वचांसि विलसन्ति। तत्र अनेके विद्वांसः किं किं लिखितवन्तः तत्तु अहं विशेषरूपेण किञ्चित् लिखितवान्, किञ्चित् मोबाइल द्वारा फोटो गृहीतवान् अस्मि। एकमेकं पद्यं मनोहरं सर्वम् इति तु विदुषां विचाराः इति सन्ति, किन्तु कवेः भावाः इति चतुर्थाध्याये सन्ति। कवेः रचना विषये ततः अपि मया गृहीताः काव्यांशाः अस्मिन्नेव प्रकरणे श्रावयिष्यन्ति। आदौ अस्माकं श्रद्धेयः डॉक्टर उमाकान्त शुक्ल महोदयः लिखन्ति आचार्य माधव देशपांडे महोदयानां विषये। आदौ एव मन्ये श्रीमन्माधव कवयो विद्वांसः सहृदयाः सुहृद्वर्याः कृष्णोपासन रसिका राजन्तां मानसे विदुषां। द्वितीयं पद्यं तेषां यस्य मनोज्ञा वाणी भीषणा यस्य प्रभामयी रुचिरा विद्वत्सभासु तिष्ठन् भाति स सारस्वतो हंसः। अयं भावः अतीव श्लाघ्यः वर्तते। अस्माकं विशिष्टाः कवयः भवन्ति कृपाराम त्रिपाठी महोदयः। सिद्धाः कवयः सन्ति ते लिखन्ति मुरली माधवो धीमान् कवीन्द्रः शास्त्रपण्डितः। मुरली माधवो धीमान् कवीन्द्रः शास्त्रपण्डितः करोति कवितां हृद्यां श्रृंगारगुण भास्वरां। यद्यपि भवतां काव्ये मया अन्योक्तिरपि दृष्टा, मया प्रकृति विषयकमपि किमपि चिन्तनं चन्द्रः कीदृशः सञ्जातः तस्य उद्धरणमपि प्रदास्यामि। बहु सुन्दरं व्याकरण विषयेपि भवद्भिः तत्र छुटिकी कृतमस्ति। व्याकरणं कीदृशं शास्त्रस्य पर्याय नेत्रिणां विषयेपि भवद्भिः रचितमस्ति इति सर्वं पठनीयमस्ति। अस्तु, दीर्घछन्दसु सौन्दर्यम्। अच्छा, भवतां दीर्घछन्दसु इति चर्चा यत्र कृता, अहं पठितवान् 10 श्लोकी रामायणं। ततः अपि उद्धरणानि मया गृहीतानि सन्ति। यदि समयः भविष्यति संचालक महोदय पक्षतः तर्हि अहं सर्वमपि उद्धरिष्यामि। दीर्घछन्दसु सौन्दर्यं तस्य सिद्धं स्वभावजं पदलालित्यमाद्यन्तं भाति वृन्दावनोपमम्। अत्र वृन्दावनोपमं माधवम् इति सर्वमपि तमेव माधवं स्मारयत् वर्तते। अस्माकं ललिताः सुकवयः पेन्ना महोदयाः सुहृद्वराः अभिवादनम् इति शीर्षकेण बहु सुन्दरं लिखितवन्तः सन्ति।
सर्वमपि पद्यं यदि पठेयं तर्हि भूयान् कालः ययि भूयात्। अथ एकं पद्यं श्रावयित्वा पुरा क्वचित् भारतशास्त्रगन्धो उपजाति। पुरा क्वचित् भारतशास्त्रगन्धो पुण्यात्मनां पुण्यपुरी समुत्थः प्रतर्पयन् प्राज्ञमनांसि सम्यक् देशे विदेशे च तथा न पुण्यः। तथा महान् माधवगन्धवाहो तथा महान् माधवगन्धवाहो वहन् सुगन्धं वरशास्त्रनिष्ठं बभौ महावारिधिम् अप्यतीत्य संप्रीडयन् शास्त्रविदां मनांसि। दिशि दिशि की जो भावना है अस्माकं गुरुवर्याणां देशान्तरङ्गता वर्तते। अयं भावः अत्यन्तमेव मनोहरः। अनेनैव प्रकारेण राष्ट्रसेवा पराङ्मुखः स्यात् कथम् इति कस्यचित् वर्तते। अच्छा, भवतामेव वर्तते स्यात् कथम् इति। हाँ, तत्तु काले भविष्यति। इदानीम् अस्तु। द्वितीय अध्याये स्मृतिकोशः अस्य ग्रन्थस्य द्वितीयः अध्यायः यः वर्तते तत्र स्मृतिकोशः। मन्ये संस्मरणानि सन्ति बहूनामपि अनुरक्तानाम् आत्मीयानां सुहृदां। तत्र अहं स्मरामि, मन्ये उज्जैनस्थानां केदार जोशी महोदयानाम् आदौ संस्मरणमस्ति। भवन्तः कालिदास समारोहस्य चलवैजयन्ती वैजयन्तीं गृह्णन्ति तत्र भाषण प्रतियोगितायाम्। इमां घटनां ते अस्यां स्मृतौ स्मृतवन्तः सन्ति इति अहं स्मरामि। बहु सुन्दरम्। अनेनैव प्रकारेण तृतीयः अध्यायः अभिव्यक्तिकोशः। चतुर्थाध्याये काव्यसमुच्चयः। अयमेव प्राणरूपात्मकः भवतां किमपि कार्यं समाजे दर्शयति। भवद्भिः किं कृतं यथा वा अस्माकं मन्ये ईशोपनिषदि वर्तते अन्ते किं कृतं स्मर इति। कदाचित् स्यात्, इदानीं स्मृतिरपि कदाचित् अपगच्छति। भवन्तः वैदर्भीरीत्यां प्रसाद गुणे अहम् अनुभवामि। सर्वं तु न पठितवान्, यत् मदर्थं सुकरमासीत् तदेव गृहीतवान् अस्मि। यतोहि यस्य दन्ताः कठोराः न भवन्ति ते नारिकेलफलं नैव तत्र भोक्तुम् उत्साहन्ते। इदानीं जम्बूकालः वर्तते, अतः एव अहं जम्बूरसवत् यानि पद्यानि भवदीयानि तानि एव सङ्कलितवान् अस्मि। भवन्तः विदेशं गताः मन्ये इदानीं क्षमन्तां कदाचित् प्रियां संस्मरन्तः लिखन्ति स्यात् कथं दूरं दूरं खलु विधिवशाद् आगतोऽहं विदेशम्। मन्दाक्रान्ता छन्दसि वर्तते। अत्यन्तमेव साधु भावना। दूरं दूरं खलु विधिवशाद् आगतोऽहं विदेश। स्वयमेव न गतः, विधिवशात्। कवेः नैपुण्यं प्रतिपदं दर्शयति काव्यमेव। अहं स्वयमेव न गतः। हानि लाभ जीवन मरण जस अपजस विधिः केनापि देवेन हृदय स्थितेन यथा नियुक्तोऽस्मि तथा करोमि। तमेव भावं कविः स्वयमेव अत्र प्रकटीकरोति। दूरं दूरं खलु विधिवशाद् आगतोऽहं विदेशं दुःखं तीव्रं स्फुरति हृदये वर्धते चात्युदग्रम्। सानुक्रोशं प्रणयिनी मयि त्वं विधायानुकम्पां लेखं त्वेतं कुरु हृदयगं दृष्टितेयं मदीयम्। लेखं त्वेतं कुरु हृदयगं दृष्टितेयं मदीयम्। कदाचित् मेघद्वारा सन्देशः प्रदीयते, अत्र लेखद्वारा सन्देशः प्रदीयते। अत्रायातः प्रियजनमपि त्वां विहाय स्वभूमौ भवति वियोगः कमपि जनं न मुञ्चति। अत्रायातः प्रियजनमपि त्वां विहाय स्वभूमौ दूरस्थं मे प्रणयि हृदयं तीव्र विस्फोटमेति। हृदय में एकदम ऐसा लग रहा है कि विस्फोट, अपने लोगों को छोड़कर विदेश आ गए, इतना दूर, 7 समुद्र पार। दीर्ये यावत् क्षणमिह पुनश्चिन्तयापि अमानो दुःखावेगात् गलित हृदयो दीन दीनत्वमात्तः।
मन्ये इदं पद्यं महाकविः कालिदासस्य मेघदूतस्य संस्मारकम् एव वर्तते। भवन्तः अत एव अभिनन्दनार्हः इति वरीयः प्रथमः पक्षः। द्वितीयः, देशान्तरं संस्कृतिः नीता भवद्भिः, अतः पुनश्च इदानीम् अयं भावः प्रकटीकृतः। अत्रापि चतुर्थे अध्याये मन्ये 36 काव्यशीर्षक द्वारा कविताः प्रस्तुताः सन्ति इति स्मरामि। अन्ये कवयः कपयः, अन्ये कवयः कपयः कविरेकः कालिदास इत्युक्ते कातिशयोक्तिः कथयतु रसिको मे शारदा भक्तः। ऐकान्तवृथायासं कुरुषे कविताक्षरैः। एतत् पद्यं सद्यः तत्र वर्तते। तेषां मन्ये यद्घूर्णयति तच्छिरं छिरः तद्वद् वर्तते तत्। ऐकान्तवृथायासं कुरुषे कविताक्षरैः अनुक्तामपि ते प्रीतिं हृदयेन शृणोम्यहम्। महाकविः कालिदासस्य सैव भावः अकथितोऽपि ज्ञायते। बहु सुन्दरं। संचालक महोदय द्वारा अहं मध्ये एव सूचनीयः, यतोहि कदा समापनीयः वक्तव्यांशः मया इति। व्याकरण विनोद शीर्षक द्वारा भवन्तः लिखितवन्तः नारिकेल इवेदं मे भाति संस्कृत वाङ्मयम्। कवेः मनोविनोदः दर्शनीयः वर्तते अत्र। नारिकेल इवेदं मे भाति संस्कृत वाङ्मयम् आदौ व्याकरणं भिद्ति रसं ततः उपायं सर्वविद्यानां सन्तो व्याकरणं विदुः उपेयं येत मन्यन्ते तान् असाध्यान् बभाषिरे। अनेनैव प्रकारेण काशी विषयेपि भवद्भिः किञ्चित् लिखिता भावना काचित्, तां भावनामहं पण्डितानां विषये कदाचित् भवितुमन्योक्ति विषये इति। वीथ्यां वीथ्यां यदा काश्यां जनाः पण्डितमानिनः, वीथ्यां वीथ्यां यदा काश्यां जनाः पण्डितमानिनः मादृशा न विजानन्ति निर्णये त्वं कोऽत्र पण्डितः। मादृशाः न विजानन्ति निर्णये त्वं कोऽत्र पण्डितः। अपण्डिताः पण्डिताश्च वादयन्ति स्वडिण्डिमान् यथा काश्यां तथा सर्वे मदीये पुण्यपत्तने। अनेन पद्येन काचित् भावना व्यक्ति भवति, यतोहि ये परंपरावादिनः भवन्ति ते नवीनतां नैव स्वीकर्तुम् उत्सहन्ते। अयमेव पक्षः कवेः इदानीं पद्येऽस्मिन् स्यूतः इति मम काचित् भावना अस्ति। अन्ते रामायण 10 श्लोकी तु चेतः प्रसादयति। अत्यन्तमेव सुन्दरम् एतत् वर्तते। एतदर्थं भवन्तः विशेषरूपेण अभिनन्दनार्हाः। अस्माकं मित्रैः अभिनन्दन ग्रंथ द्वारा भवतां समज्यां कुर्वन्तः सन्ति, तत्तु अत्यन्तमेव साधु। यतोहि अनेन यत् क्रियते अस्माकं समाजस्य ये कर्तारः सन्ति तेपि कदाचित् ज्ञास्यन्ति यत् निर्व्याजं संस्कृते सेवा यदि क्रियते तर्हि जनाः स्मरन्ति। कृतज्ञाः सन्ति लोके, कृतज्ञाः न सन्ति। कृतज्ञानां तु पृथ्वी एव, किन्तु कृतज्ञाः अपि सन्ति। यथा सत्येन तपते रवि सत्येन वाति वायुश्च सत्यं सर्वं प्रतिष्ठितं। तर्हि भवन्तः लिखितवन्तः रामो योध्यापतिर्मे वसतु हृदि सदा दीर्घच्छन्द प्रयोगः। रामो योध्यापतिर्मे वसतु हृदि सदा धर्मदीपो जगत्यां नित्यं चर्यां तदीयां स्मरतु मम मनो विस्मयं वर्धयन्तीं। त्रेतायां जात जन्मा रघुपतिरगमद्दक्षिणस्यां दिशायां। त्रेतायां जात जन्मा रघुपतिरगमद्दक्षिणस्यां दिशायां। लंकाधीशं निहन्तुं जनक नृपसुतां मोक्तुमुद्दण्डधन्वा। उद्दण्डधन्वा एकमेकं विशेषणम् अन्वेष्टव्यम्। कवेः प्रतिभा तत्रैव प्रस्फुटिता भवति यत्र स्वकीयं विशेषणं भवति, पदं स्वकीयं भवति। तदेव प्रतिभाति यत्
अस्मिन् कवित्वं स्फुरत्। षष्ठं पद्यं पठामि। इदानीं तत्र दर्दुरोत्प्लुतिन्यायेन गच्छामि। श्रुत्वा क्रोशं भगिन्या शूर्पणखायाः नासिकाच्छेदनं जातं। षष्ठे पद्ये श्रुत्वा क्रोशं भगिन्या अतिशयकुपितो रावणो दानवोऽसौ। श्रुत्वा क्रोशं भगिन्या अतिशयकुपितो रावणो दानवोऽसौ आयातो यत्र रामो वसति घनवने दण्डके रामचन्द्रः कृत्वा दूरं कुटीरात् दशरथतनयं मायया राक्षसोऽसौ सीतामेकाकिनीं ताम् अहरदपि च तां स्वां पुरीं प्रत्यनैषीत्। अन्तिमं सेतुं बद्धार्णवेशौ चपल तरगति सेतुं बद्धार्णवेशौ चपल तरगति प्राप्य लंकापुरीं तां सभ्राता वानरैश्च प्रमथित सकला मित्र सैन्यः स रामः लंकाधीशं निहत्य प्रियजनकसुतां मोचयामास वीरः। रामादायातिवेगात् पुनरगमदसौ राघवः स्वामयोध्याम् इति रामायणम्। पश्चात् रावण कुंभकर्ण हननम् एतद्धि रामायणम्। अस्तु माधवः रामायणं रचयति, रामः माधवीं वृत्तिं रचयति। इयमेव भावना अस्माकं सर्वदैव स्फुरिता स्यात् इति अहम् अनुमिनोमि। पंचमे माधव काव्य समीक्षणं वर्तते, तस्य विषये तु अस्माकम् आचार्याः अग्रे वदिष्यन्ति एव। अहम् अनुभवामि अस्माकं सर्वेपि यथा वा गुरुवर्याणां परिवारपक्षतः आनन्दवर्धन भ्रातरः इदानीं तत्र दृष्टिपथम् आयाताः, अन्ये भवन्तः सर्वेपि अभिनन्दनार्हाः एव सन्ति। वक्तव्यं तु बहु अधिकमस्ति, किन्तु अत्रैव तत्र विरमामि। यतोहि परिषदि यत्र विद्वांसः स्युः अस्माकं श्रद्धेयाः स्युः, विशेषरूपेण अस्माकं श्रद्धेयाः पाठक महोदयाः कुलपतिवर्याः इदानीं दृष्टिपथम् आयाताः। सादरं तान् प्रणमन् भवतः सर्वान् अपि प्रणमन् अहं विरमामि। अमरवाणी विजयताम् विजयताम् अमरवाणी। नमो नमः। वयं सर्वेपि भृशम् अनुगृहीताः। वस्तुतः वयं सर्वेपि पुण्यशालिनः स्मः। संस्कृतविद्यायां प्रवेशः भाग्यात् भवति, पुण्यात् भवति। अतः अग्रे विद्वद्भाषणाय कल्लिचैडुरुचि विश्वनाथ कृष्णन् गुरुवर्यं